श्रीपराशर भट्टार्यः श्रीरङ्गेशपुरोहितः श्रीवत्साङ्कसुतः श्रीमान् श्रेयसे मेस्तु भूयसे। सप्तप्राकारमध्ये सरसिजमुकुलोद्भासमाने विमाने कावेरी मध्यदेशे मृदुतरफणिराड्भोगपर्यङ्कभागे निद्रामुद्राभिरामम् कटिनिकटशिरः पार्श्वविन्यस्तहस्तम् पद्माधात्रीकराभ्याम् परिचितचरणं रङ्गराजं भजेऽहम्। कस्तूरीकलितोर्ध्वपुण्ड्रतिलकं कर्णान्तलोलेक्षणम् मुग्धस्मेरमनोहराधरदलं मुक्ताकिरीटोज्ज्वलम् पश्यन्मानस पश्यतो हररुचिं पर्यायपङ्केरुहम् श्रीरङ्गाधिपतेः कदानुवदनं सेवेय भूयोऽप्यहम्। कदाहं कावेरी तटपरिसरे रङ्गनगरे शयानं भोगीन्द्रे शतमखमणिश्यामलरुचिम् उपासीन क्रोशन् मधुमथन नारायण हरे मुरारे गोविन्देत्यनिशमनुनेष्यामि दिवसाम्। कदाहं कावेरी विमलसलिले वीतकलुषोभवेयम् तत्तीरे श्रममुषिवसेयं घनवने कदा वा तत्पुण्ये महति पुलिने मङ्गलगुणं भजेयं रङ्गेशं कमलनयनं शेषशयनम्। पूगीकण्ठद्वय ससरसस्निग्धनीरोपकण्ठाम् आविर्मोदस्तिमितशकुनानूदित ब्रह्मघोषाम् मार्गे मार्गे पथिकनिवहैरुञ्च्यमानापवर्गाम् पश्येयं तां पुनरपि पुरीं श्रीमतीं रङ्गधाम्नः। न जातु